सप्तहोत्राः सप्तधात्वा ददन्ति सप्तयो नीरावृणस्वाघटेन स्वाहा चप्पल కొట్టండి వెంకటేశ్వర భగవాన్ की जय शुभ सदाम्यरुषाभिधेनो स्तुदुघाः पूयमानः अभिचन्द्रा भक्तवेनो हिरण्याभ्यस्तानथिनो देवसोमा वस्त्राणि वसावसाधे युगोरच्छिद्रावन्तमोहसर्गाः अवामिरतमनुगानि विश्वर्तेन मित्रावरुणासदेथे ओषधयस्तं वदन्ते सोमेन सह राज्ञा यस्मै करोति ब्राह्मणस्तमूराजन्वारयामसि इयं मधुरिमागुं समेत पश्यताम् सौभाग्यमस्ते दत्वायाधास्तं विपरेतनाः यासने बालीया राकाया सरस्वती इन्द्राणे वह्व ऊतये वरुणानि स्वस्तये प्रेमगञ्यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् या फलनीर्या फला पुष्पायाश्च पुष्पिणीः बृहस्पतिर्प्रचोदास्तानो मुञ्चन्वमोहसः सम्पदन्ते सोमेन सह राज्ञा यस्मै करोति ब्राह्मणस्तमूढाजन्वारयामसि पुष्पावते प्रसोमते फलगिने फलाहुका अश्वाय वसतिर्वरेर्मेरुधः पारजिष्णवः पुष्पवान् प्रजावान् पशुवान् भवति चन्द्रमा वा अपां पुष्पम् पुष्पवान् प्रजावान् पशुवान् भवति काण्डात् काण्डात् प्रलोहन्ते परपरे एवानो दोर्वे प्रदनु सहस्रेण शतेन च देवे शतमूला शताङ्कुरा सर्वगो हरतु मे भावं दूर्वादस्वप्ननाशिनी हुते मुक्तमाच्युहोते